पुष्टिमयो ॐ चन्दनस्य महापुण्यं पवित्रः पापनाशनम् आपदाहरते नित्यं लक्ष्मी वसति सर्वदा। ॐ श्री हरि श्री विष्णु पापहं पापकर्महं पापत्वं पापसम्भवः त्राहि मां पुण्डरीकाक्षो सर्वपापं हरो हरिः। अपवित्रो पवित्रो वा सर्वागतो विवाह विष्णु शरणमात्रेण सर्वपापो प्रमुच्यते। कराभ्यां धवादाय करपृष्ठे तदर्शनात् हस्तसतो कुर्यात् करयो गन्धनिर्णयोः रवीन्द्रसिंह दैव गात्री छन्द वटु देवता ह्रीं बीजं ह्रीं शक्तिः वटु धारणे विनियोगः। त्वं ब्रह्मा त्वं विष्णु त्वं त्वं प्रजापति त्वमेवं जगतगनाथ वटुरूपो नमस्तुते। अतुषि कुसुमं श्यामं पद्माखं पीतवाससं कदम्ब मलिनं कृष्ण ध्यायुतं नास्ति दुर्गति तावतेषां जयस्तेषां कृततेषां पराजय देशनविधिवरश्यामं हृदयस्तु जनार्दनम् अभिमितातसीधार्थं भुजसज्जहस्राश्रे गङ्गाभ्याश्रितात्रागत्सो गङ्गेश्च जमुनेश्चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधि मम कुरुक्षेत्र भया गङ्गा प्रवास पुष्कराणि च एतान पुण्यतीर्थानि। वैवाहिक कमिकर्तव्येः वरधरादिकर्म गोपाकक्षुतेन सङ्कल्पादिकर्म सङ्कल्पमहं श्रीगुरुभ्यो ॐ विष्णु सर्वेभ्यो देवेभ्यो नमः, सर्वेभ्यो ब्राह्मणेभ्यो नमः। देव अग्नि दशदिक्पाल जगन्नाथ बलभद्र सुभद्रा देव्यै नमः। पशुपति ତ୍ର୍ୟମ୍ବକାୟ ରାମଦେବତୀ ବୁଢ଼ୀବାସ ଗ୍ରାମ ଦେବତାୟ ନମଃ। ମୁକ୍ତାଶୁଣୀ ବ୍ରାହ୍ମଣୀ ଗ୍ରାମ ଦେବତାୟ ନମଃ। ଅସ୍ମଦం ଶୁଭମସ୍ତୁ, ଶୁଭମସ୍ତୁ, ଶୁଭମସ୍ତୁ। ॐ दीपं अग्निमूर्धादिवकुपतपतेः अग्नये नमः। अग्निदेवममावहामि। अग्निदेवाय स्वस्थानं प्रत्यज्य यस्थान अत्र यः गच्छ यः तिष्ठः प्रदिष्ठं जागुरहारं। ॐ हात। ॐ दीपं ज्योति परं ब्रह्म दीपं ज्योति जनार्दन दीपं ज्योति हरेन्द्र पाप पूजा दीपं नमस्तुते। त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वं प्रजापति त्वमेवं जगन्नाथ अग्निरूपं नमस्तुते। भगवत्सः अग्नये सन्तुष्टा वरदो भवः। हिताय ସୂର୍ଯ୍ୟ ଟିକେ ଦଳ ଦିଅ, ହାତ ଦିପଟେ ଦଳ। ଏହି ସୂର୍ଯ୍ୟ ସହସ୍ରାଂଶୁ ତେଜରାଶो ଜଗତପତେ ଅନୁକମ୍ପାୟନ ଭକ୍ତ୍ୟାः ସୂର୍ଯ୍ୟାରକ୍ଷं ନମସ୍ତୁତେ। ଚନ୍ଦନ ଟିକେ ସେ ସିନ୍ଦୁର ଟିକେ ଦେ। ଓಂ ଆଂ ହ୍ରୀଂ କ୍ରଂ ଚନ୍ଦ୍ର ବଂ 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 ସଂଯମ ଜଙ୍ଗସ୍ୟ ପ୍ରାଣ ପ୍ରତିଷ୍ଠନ୍ତୁ ପ୍ରାଣ ଖେଳନ୍ତୁ ଦେବତମସ୍ଥାୟ ମା ମହିତକସ୍ୟ ରାକ୍ଷାଶାସ୍ତ୍ର ବେତାଳାସ୍ୟ ବିଶାଶାସ୍ତ୍ର ସରୀସୃପା ଅପସର୍ପନ୍ତେ ଭୂତେ ପୂଜା କର୍ମ କରୋମିହಂ। ବାବା, ଟିକେ ଜଳ ଦେବୁ ସୂର୍ଯ୍ୟକୁ। ସୂର୍ଯ୍ୟାଗ୍ରହାୟ ସନ୍ତୁଷ୍ଟो ବ୍ରତ ଭବାନ ସୂର୍ଯ୍ୟ ମହାରାୟ ଆସନ ନମଃ, ପାଦାସନ ନମଃ, ପାଦ୍ୟୟ ନମଃ, ଅର୍ଘ୍ୟଂ ସ୍ୱାହା, ଗନ୍ଧେ ନମଃ, ପୁଷ୍ପାଣି ଭୂଷଟ୍। ଓಂ ହେତାୟं ଜବା କୁସୁମ ସଂକାଶಂ କାଶ୍ୟପେୟ ମହାଦ୍ୱତେ ଧାନ୍ତ୍ୱାରେ ସର୍ବପାପଘ୍ନୋ ପ୍ରଣତସ୍ମି ଦିବାକର। ସୂର୍ଯ୍ୟାୟ ଦୀପ ଚକ୍ଷୁରାଦି କୃପୟ। ତଳେ ଟିକେ ଲଗା, ସେ ସୂର୍ଯ୍ୟଙ୍କ ପାଖରେ, ଏ ଆଖି ପାଖରେ ଟିକେ ଲଗେଇ ଦିଅ। ଦିବ୍ୟ ଚକ୍ଷୁରାଗତಂ ଶ୍ରୀ ବିଷ୍ଣୁମେ ଶ୍ରୀ ନାରାୟଣାୟ ସନ୍ତୁଷ୍ଟୋ ଭବତୁ ଭବଃ। अस्मनं तुलसीवशदाय विद्महे वैश्यदेवाय धीमहि तन्नो वैश्य प्रचोदयात्। ॐ घोरसिद्धरित्रिभ्ये नमः। हरिद्रव्ये नमामहामि। हरिद्रव्ये सुस्थान तेज यः अत्र यः गच्छ यः तिष्ठ अत्राधिष्ठं जाग्रहाण माता धरित्री जननी दया हृदया सती सत सन्ति देवा। यज्ञेश्वराय सन्तुष्टो वरदो भव। হ্যালো। ఓం శ్రీయచ్చతే లక్ష్మీసో పత్రంగోరా। गात्रे पार्श्वव्यातं सर्वलोकमविष्टामविसाङ्गितिः पुष्पयं पुष्पणां अभिर्च्यः। ओम हिरण्यगर्भा समवर्तताये अक्षतेनार्चर्यं करोमि सोऽर्चितामस्तु। ओम श्रीचते लब्धिसूलत्रिंगुलग्रे पार्श्वनकतव्यातं सर्वलोकमविष्टामविसान्निधिः पुष्पयं पुष्पणामवेच्य। ସାଙ୍ଗେ ସାଙ୍ଗେ ରେଡି ପୁରା ଡେରି ହେଲାଣି ନା, ଗୋଟେ ପାଡ଼ି ଗୋଟେ ପାଗଳା କରି।